अस्मद्गुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमती आदिवन चटिकोपेतेंद्र महादेशकार ఇవాటి రోజు కొంచెం లేట్ అయింది. చెప్పుకుందాము కరోనా వైరస్ గురించి. మీరు మీ కుటుంబ సభ్యులు, మీ గోత్రము, మీ పిల్లల పేర్లు అందరూ తలుచుకోండి. మీ ఆచార్యుల పేర్లు తలుచుకోండి. తలుచుకున్నాక మొదలుపెడదాం. श्री गोविंद गोविंद श्री गोविंद गोविंद एवं विशेषण विशिष्टाय अस्यां सुबधितो श्री भगवदाज्ञाय भगवत कैंकर्य रूपम अस्माकं सहकुटुंबानां एवं मम देशे मम राष्ट्रे मम प्रान्ते मम गृहे करोना नाम कीटक कोविड-19 नाम कीटक विषवायु पीड़ परिहारार्थम सकल जन आयुर आरोग्यता सिद्ध्यर्थम शरीर आरोग्य दृढ़गात्रता सिद्ध्यर्थम मम शरीरे वर्तमान वरिष्यमान सूचित आगामी वात पित्त कफोपद्रव प्रभृति नाना हेतु निमित्त सर्व जर्व सर्व स्वर उपशमन द्वारा समस्त आयुष्य आरोग्य अभिवृद्ध्यर्थम विश्व शांत्यर्थम श्री भूनीला समेत श्री स्वामिनः परिपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थम श्री विष्णु सहस्रनाम जपम अहं करिष्ये इति संकल्प्य आपदामपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्. ఇప్పుడు విష్ణు సహస్రనామ స్తోత్రం. शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्याभ्या पारिषद्भ्या पर्षतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुखदातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे. ओं नमो विष्णवे प्रभविष्णवे. श्री वैशम्पायनोवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषत. युधिष्ठिरोवाच किमेकं दैवतं लोके किं वापेकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवा शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्. श्रीभीष्मोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततो स्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् सुवनमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत्. ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययपिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये. विष्णोर्नाम सहस्रस्य वेदव्यासो महामुनिः चन्द्रानुष्टुप्तदा देवो भगवान् देवकीसुतः अमृतां सोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य सान्ध्यर्धे विनियुज्यते. विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्. अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां सूद्भवो भानुरिति बीजं
देवकी नन्दनश्रेष्ठेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकं साङ्गदन्वागदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं ऋषामासामगस्सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे सुषमणिविरसत्सैकतैमौक्तिकानां मालायुक्तासनस्तस्फटिकमणिनिभैमौक्तिकैमण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैमुक्तपीयूषवर्षैः आनन्देन पुनीया अरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वेदसुनिलच्चन्द्रसूर्यौ च नेत्रे कर्णावासासिरोध्यौ मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरकगो भोगे गन्धर्वदैत्यैः चित्रं रम्यते त्वं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ शरो नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृश्यं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षःसरसोऽभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् हरिः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतभृद्भूतबुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वसिद्धिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरेश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनाधिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्वष्टस्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रदर्दनः प्रभूतश्रितकुब्धामा पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञा कृतिरात्मवान् सुरेशरणं शर्मा विश्वरेता प्रजाभवः अह संवत्सरो व्याला प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धि सिद्धि सर्वाधिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्या समात्मा संवितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रू विश्वयोनिश्रुचिश्रवाः अमृत शाश्वतस्थानो वररोहो महातपाः सर्वग सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्द्रंशा चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाजिजः अनगो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांसो अमोघः सुशिरोर्जितः अतीन्द्रसंग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यो श्रीमान् अमेयात्मा महाद्रिधृत महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरेर्चेर्दमनो हंसा सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक् स्थिरः अजो दुर्मर्शनः शास्त्रा विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषश्रद्धे वाचस्पतिरुदारदेः अग्रणी ग्रामणी श्रीमान् न्यायो किरणः सहस्रमूर्धा विश्वात्मा सहस्र आवर्तनो निवृत्तात्मा संवर्तको वह्नि अनिलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वसृट् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधो जघ्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः
सिद्धार्थ सिद्धि संकल्प सिद्धिदा सिद्धि साधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप सिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधरा प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रा चन्द्रां सुर्भास्करद्युतिः अमृतांसूद्भवो बाणस्य स बिन्दुसुरेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः नाथः पावनः पावनो नरः कामः कामकृत्कान्ता कामः कामप्रभुः युगादियुगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नंशो वृषः क्रोधः महीधरः अच्युत प्रदित प्राण प्राणतो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कन्द स्कन्दधरो दुर्यो वरदो वायुवाहनः आदिदेव पुरन्दरः अशोकस्तारणस्तारा सूरः सौरिजनेश्वरः त्रिलोकात्मा त्रिलोकेश अनुकूलशतावर्ता पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भा शरीरवृत अतुलशरभो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवात्सलनित्ययः विक्षरोहितो मार्गो हेतुर्दामोदरसाः महीधरो महाभागो वेगवानविलासनः बुद्धवक्षोभनो देवा श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थाना संस्थानस्थानतो ध्रुवः परधे परमस्पष्ट तुष्टपुष्टसुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठं पुरुषप्राण प्राणद प्रणवप्रदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुसुदर्शनकाला परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणो प्रमाणं बीजमगेयम् अर्धो नर्धो महाकोशो महाभोगो महाग्रहः अनिर्विन्नस्तविष्टो भूधर्मयोगो महामकः नक्षत्रनेमि नक्षत्री क्षमः क्षाम समीहनः यज्ञयुज्यो महेज्यश्च क्रतुसद्रं सतां गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृता सुमुख सूक्ष्म सुकोश सुकृत सुहृद मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन कर्मकृत वसरो वसलो वसे रत्नगर्भोदनेश्वरः धर्मकुद्धर्मे सदक्षरं वसदक्षरम् अभिज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमि स्वस्थस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतमृद्गोक्ता कवीन्द्रो भूरिदक्षिणः सोमगोमृतपस्सोमा पुरुजिपुरुसत्तमः विनयोजे सत्यसन्धो दासार्हस्सात्वदाम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिसोऽन्तकः अजो महर्हस्वाभाव्यो जिता मित्रा प्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्म कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदत्रिसाध्यक्ष महाशुभ्रकृतान्तकृत महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो कबीरो गहनो गुप्तशक्रगदाधरः वेदास्वाङ्गो दृज्जित कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महामनाः भगवान् भगवानन्दे वनमाली हरायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाकण्डपरसुर्दारो द्रव्यप्रदः दिवसुक् सर्वदुर्व्यासो वाचस्पतिरयो निजः त्रिसामासामगसामा निर्वाणं भेषजं विशक संन्यासकृच्छमशान्तो निष्ठा शान्तिपरायणः शुभाङ्गशान्तिद्रष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृतात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बरः श्रीधा श्रीसा श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेया श्रीमान् लोकत्रयाश्रयः स्वक्षस्वं वसदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा संकीर्तिश्चिन्न संशयः उदीर्न सर्वचक्षुषो अनीशः शाश्वतस्थिरः भूषयो भूषणो भूति विशोकशोकनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथा प्रद्युम्नो मितविक्रमः
सूरि सूर सूरजनेश्वरः त्रिलोकात्मा त्रिलोके सख्ये सवख्ये सिंहा हरिः कामदेवा कामबाला कामे कान्तकृतागमः अनिर्देश्य पूर्विष्णो वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासा सुयामनः भूतावासो वासुदेवः सर्वासु निलयो नरः दर्पः दर्पदो दृष्टो दुर्धरो दावराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता सिद्धमूर्ति सिताननः एको नैकस्सवक्किं यन्तन्पदमनुत्तमं लोकबन्धर्योकनादो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो पराङ्गश्चन्दनाङ्गदे वीरः विषमशून्यो कृतासीरचलशरः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत सुमेधा मेजदोदन्या सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रकृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूहा चतुर्गतिः चतुरात्मा चतुर्भावा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्त्रिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गस्तुतन्तुस्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाह्रदो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दा पर्जन्यः पावनो निलः अमृतासो अमृतपो सर्वज्ञः सर्वतोमुखः सुलभः सिद्धः सिद्धः चतुषि चतुर्धावनः न्यग्रोधो दुर्बलो स्वस्था चाणूरान्द्रनिषूदनः सहस्रार्चै सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनगोचिन्तो भयनाशनः अणबृहत्पुरुषस्थूलो गुणभृन्निर्गुणो महान् अतृतस्वतृतस्वास्य प्राग्वं सोपं सवर्धनः भारभृत्कथितो योगी योगी सर्वकामदः आश्रमश्रवणक्षामा सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैकादवः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्या सत्यधर्मपरायणः अभिप्राया प्रियार्होर्हा प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्विभु विभुः रविर्विरोचन सूर्य सविता रविलोचनः अनन्तो हुतमुद्भोक्ता सुगदो नैकदोग्रजः अनिर्भिन्न सुधामर्षे लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तितः स्वस्ति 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 दक्षिणः अरौद्र कुण्डली चक्रे विक्रम योजित शासनः सप्तातिका सप्तसः शिशिरस्सर्वरीकरः अक्रूरपेसलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वेदभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षण सन्तो जीवन पर्यवस्थितः अनन्तरूपो अनन्तश्रीजितमन्युर्भयावः चतुरश्लोक वीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्मादि भीमो भीम पराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वगः सर्पदाचारा प्राणद प्रणवप्रणः प्रमाणं प्राणनिलय प्राणदो प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भवस्वस्तरुस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञ यज्ञाङ्गो यज्ञवाहनः यज्ञकृत्यज्ञकृत्यज्ञी यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैगानः सामगायिनः देवकी नन्दन श्रेष्ठाक्षिति सत्पापनासनः शङ्खबृन्नन्दकी चक्री साङ्गधन्वागदाधरः रदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खबृन्नन्दकी चक्री साङ्गधन्वागदाधरः रदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ओं नमः इति वनमालीगदेशाङ्गे शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षत् वनमालीगदेशाङ्गे शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षत् मళ్ళీ చదువుదాము
विश्वं विष्णुर्वषट्कारो भूत भव्य भवत्प्रभुः भूतकृद्भूत बुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवसाणो भूताभिर्निरव्ययः संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेय ऋषिकेश पद्मनाभो मनप्रभुः विश्वकर्मा मनुस्पष्ट स्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्षा प्रतर्दनः प्रबोधश्रुतगुब्धामा पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शा कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवत्सरो व्याला प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्धि सिद्धि सर्वाधिरच्युतः वृषा कपिरमेयात्मा सर्वयोग विनिश्रुतः वसुर्वसुमना सत्या समात्मा संमित समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रो विश्वयोनिश्रुचिश्रवाः अमृत शाश्वत स्थाणो वरारोहो महातपाः सर्वग सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्वंशा चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाजिजः अनगो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांसो अमोघः सुशिरोर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो वधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यो श्रीमान् अमेयात्मा महाधृधृत महेश्वासो महीवर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविन्दपतिः मरेचेर्तमनोहंसा सुपन्नो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंहा सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्शनशास्त्र विस्तृतात्मा सुरारिः गुरुर्गुरुतमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषश्रवी वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपाद आवर्तनो निवृतात्मा संवृत संप्रमर्दनः अह संवर्तको वही अनिलोधरणीधरः सुप्रसादा प्रसन्नात्मा विश्वश्रुत् विश्वभुक् विभुः सर्कर्ता सत्कृतः साधो जन्मन् नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टाशिष्टकृच्छुचिः सिद्धार्थ सिद्धिसङ्कल्पः सिद्धिदा सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नायकरूपो बृहद्रूपा शिविविष्टप्रकाशनः ओजस्तेजो दुतिधरा प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्राचिन्द्रान् सुरभास्करद्युतिः अमृतांशूर्भवो विद्वांसुरेश्वरः औषधं जगतः सेतु सत्यधर्मपरायणः भूतभव्य भवन्नाथ पावनः पावनो नलः कामः कामकृत्कान्ता कामः कामप्रदप्रभुः युगादियुगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजितानन्दजित इष्टो विशिष्ट शिष्टेष्ट शिखण्डीनंशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अजत प्रहित प्राण प्राणो वासवानुजः अपाम्नितिरधिष्ठानाम् अप्रमत्त प्रतिष्ठितः स्कन्द स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो आदिदेव पुरन्दरः अशोकस्तारमस्तारा सूरः सौरिजनेश्वरः त्रिलोकात्मा अनुकूलसितावर्ता पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भा शरीरभृत महाधीरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलस्य भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरोहितो मार्गो हेतुर्दामोदरस्राः महीधरो महाभागो वेगवानमितासनः उद्भवक्षोभनो देवा श्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवसाना संस्थानस्थानदो ध्रुवः
परधि परम स्पष्ट तुष्ट पुष्ट सुपेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राणद प्रणव पृदुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरदक्षिणः ऋतुसुदर्शन कालाभरणेष्टि परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानो प्रमाणं बीजमव्ययम् अर्धो नड्डो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविश्वो भूधर्मयुगो महामगः नक्षत्रनेमि नक्षत्रे क्षमः क्षाम समीहनः यज्ञयुजो महेज्यश्च क्रतुशत्रुं सदागतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृता सुमुखा सूक्ष्मा सुघोष सुकृत सुहृत मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववसो व्यापी नैकात्मा नैककर्मकृत वसरो वसलो वसी रत्नगर्भो धनेश्वरः धर्मकुद्धर्मी सदक्षरम् असदक्षरम् अविज्ञाता सहस्रांशो विधाता कृतलक्षणः गमस्तिने विश्वस्तस्ता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्गोप्ता कवीन्द्रो भूरिदक्षिणः सोमगोमृतपसोमा पुरुजे पुरुषोत्तमः विनयो जय सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महवगदुसोऽन्तकः अजो महार्ह स्वाभाव्यो जितामित्रा प्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेधिनीपतिः त्रिपदात्रिसाध्यक्षा महाशृङ्गकृतान्तकृत महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो कविरो गहनो गुप्तशेखरविदारः वेदास्वाङ्गोजित कृष्णो दृढसङ्कर्षणोच्युतः वर्णो वारणो वृक्षा पुष्कराक्षो महामनाः भगवान् भगवानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्कविसत्तमः सुधन्वाकण्डकर्षदारुणो दर्णप्रदः दिवसुक् सर्वदिव्यासो वाचस्पतिरयो निजः विसामासामकसामभेषजं विशक संन्यासकृच्छलशान्तो निष्ठा शान्तिपरायणः शुभाङ्गशान्तिदर्शष्टा कुमुदकुमलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बरः श्रीधर श्रीसा श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेया श्रीमान् लोकत्रयाश्रयः स्वक्षस्वाङ्गसदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा संकीर्तिश्चिन्न संशयः उदीर्ण सर्वचक्षु अनीश शाश्वत स्थिरः भूषयो भूषणो भूति विशोकशोकनाशनः अर्चिष्मानर्चित कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरा सूरः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवकेशिहा हरिः कामधाव्या कामपाला कामी कान्तकृतागमः अनिर्देशो गुरुविष्णु वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः सव्यस्तवक्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठा सन्निवासा सुयामनः भूतावासो वासुदेवः सर्वासु निलयो नरः दर्पः दर्पदो दृष्टो दुर्धरो पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तासितमूर्ति शताननः एको नैकः समः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमशून्यो कृताशीरजलशलः अमानीमानतो मान्यो लोकस्वामी त्रिलोकधृत सुमेधामेधुजोधन्या सत्यमेधादरादरः तेजो वृषो दुतिधरः सर्वशस्त्रवृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूहा चतुर्गतिः चतुरात्मा चतुर्भावा चतुर्वेदविदेकपात् समावर्तो निवृतात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गस्तुतन्तुस्तन्तवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाभा सुलोचनः अर्को वागसन शृङ्गे जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वर महाकर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्द वर्जन्यः पावनमयः
अमृतासो अमृतपो सर्वज्ञ सर्वतोमुखः सुलभस्य वृतसिक्ता चतुर्षष्ट्यस्वस्ता चाणूराग्रनिषूदनः सहस्राची सप्तजिह्वा सप्तैका सप्तवाहनः अमूर्तिरनगोचिन्त्यो भ्रैकृभ्रैनासनः अणुबृहत् योगी योगी आश्रमश्रमणक्षाम सुपन्नो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् परायणः अभिप्राय प्रियादोः प्रियाकृति विहाय सगतिर्ज्योति सुरुचिर्विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तोक्तबुद्बोक्ता सुखदुर्नैकदोग्रजः अनिर्विघ्नसदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलव्ययः स्वस्ति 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 दक्षिणः योजितशासनः शब्दादिगा शब्दसः शिशिरस्यर्वरीकरः अक्रूरप्रेषदो दक्षो दक्षिणक्षमिनाम्बरः विपत्तमो वेदभयं पुण्यश्रवणकीर्तनः उत्तारिणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपो अनन्तश्री चितमन्युर्भयावः चतुरश्रो गभीरात्मा विदिशोऽव्यादिशोदिशः अनाधिर्भूर्भुवो लक्ष्मी सुधीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वगः सर्पदाचारा प्राणदः प्रणवः प्रमाणं प्राणनिलयं प्राणदृक्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भवस्वस्थरुस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञप्रत्यज्ञप्रत्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तकृतयज्ञगुह्यमन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकी नन्दन षष्ठाक्षरी सपापनासनः शङ्खबृन्नन्दकी चक्री साङ्गधन्वागदाधरः तदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खबृन्नन्दकी चक्री साङ्गधन्वागदाधरः तदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ओम नमः इति वनमाली गदी सांगी संगी चक्री चनंदकी श्रीमान नारायणो विष्णुर्वासुदेवो गिरक्षत वनमाली गदी सांगी संगी चक्री चनंदकी श्रीमान नारायणो विष्णुर्वासुदेवो गिरक्षत మళ్ళీ ఇంకోసారి చదువుదాం हरि ओम विश्वं विष्णुर्वशक्कारो भूतभव्यभवप्रभुः भूतकृद्भूतबुद्धावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षरे एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहबहु श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणु भूताभिर्मिद्रव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्याविष्कराक्षो महास्वरः अनाभिनिधनो धाता विधाता धातुरुत्तमः अप्रमेय ऋषिकेशा पद्मनाभो मलप्रभुः विश्वकर्मा मनुस्वष्ट सविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्षा प्रदर्दनः प्रभूतश्रुतिबुद्धामा पवित्रं मङ्गलं परम् हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वे मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श्या कृतज्ञा कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवत्सरो व्याळा प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धा सिद्धिः सर्वाभिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्या समात्मा संहितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रोभशिरापभ्रू विश्वयोनिशुचिश्रवाः अमृत शाश्वतस्थाणु वरारोहो महातपाः सर्वग सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षा सुराध्यक्षो धर्माध्यक्षा कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्द्रंशा चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः
अनगो विजयोजेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनभ्रं सूरमो भ्रसुचिरोजितः अतीन्द्र संग्रह सर्गो धृतात्मानि अमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यो श्रीमान् अमेयात्मा महाधृत महेश्वासो महीभर्ता श्रीनिवास सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरेचिर्गमनो हंसा सुपर्णो भुजगोत्तमः हिरण्यनाभसुदपा पद्मनाभा प्रजापतिः अमृत्युक् सर्वदृक्सिंहा सन्दाता सन्धिमास्तिरः अजो दुर्मर्शन शास्त्रा विश्रुतात्मा सुरारिः गुरुर्गुरुतमो दामा सत्यः सत्यपराक्रमः निमिषो निमिषश्चद्वे वाचस्पतिरुदारदेः अग्रणी ग्रामणी श्रीमान् न्यायो नीता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अह संवर्तको वह्नि अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वबुद्धिभुः सत्कर्ता सत्कृतः साधो नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टाशिष्टप्रच्युतिः सिद्धार्था सिद्धिसङ्कल्पः सिद्धिदा सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तसुसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः दैकरूपो बृहद्रूपकासनः ओजस्तेजो दुतिधरा प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्राचन्द्रां सुरभास्करद्युतिः अमृतांशुर्भवो भानुस्य स बिन्दुस्सुरेश्वरः औषधं जगतसेतो सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पावनः पावनो नरः काम काम प्रद प्रभुः युगादियुगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डीनांशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अचत प्रदित प्राण प्राणतो वासवानुजः अपाम्निधिरधिष्ठानाम् अप्रमत्तः प्रतिष्ठितः स्कन्द स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो आदिदेव पुरन्दरः अशोकस्तारणस्तारा सूर्यसौरिजनेश्वरः अनुकूलसदावर्ता पत्नी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षो पद्मगर्भा शरीरभृत महर्देवो वृद्धात्मा महाक्षोकरुणध्वजः अतुलस्य नभो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासरः उद्भवक्षोभनो देवा श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता कहनो गुहा व्यवसायो व्यवस्थान संस्थानस्थानो ध्रुवः परदी परमस्पष्ट तुष्ट पुष्ट सुप्रेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राण प्राणद प्रणवमृदुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरदंशजः ऋतुसुरसनकाला परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानो प्रमाणं बीजमव्ययम् अर्धोनर्धो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भूधर्मयुगो महामकः नक्षत्रनेमि नक्षत्री क्षमः क्षामसमीहनः यज्ञैज्यो महेज्यस्य क्रतुसत्रं सताङ्गतिः सर्वदर्शी निवृतात्मा सर्वज्ञो ज्ञानमुत्तमम् सुकृता सुमुखा सूक्ष्मा सुकोश सुकृत सुहृदु मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वं सोव्यापी नैकात्मा नैककर्मकृत वसरो वसलो वसी रत्नगर्भोदनेश्वरः धर्मकुद्धर्मी सदक्षरम् असदक्षरम् अभिज्ञाता सहस्रो विधाता कृतलक्षणः गभस्तिनेमि स्वस्तस्तः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्गोप्ता कपीन्द्रो भूरिदक्षिणः सोमपामृतः सोमा पुरुषित्पुरुषोत्तमः जीवो विनीता साक्षी मुकुंदो मितविक्रमः अंभो निधिरनन्तात्मा महोदधिः अजो महाः स्वाभाव्योजितः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः शृंगकृतान्तकृत महावराहो गोविन्दा सुषेण करकाङ्गदी घोष्यो कबीरो गहनो गुप्तशेखरगदाधरः वेदास्मङ्गो जित कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महामनाः भगवान् भगवानन्दे वनमानः
आदित्यो ज्योतिरादित्य स विष्णुर्गति सप्तमः सुधन्वा कण्ठपरशुर्दारुणो द्रविणप्रदः दिवसुः सर्वदृप्यासो वाचस्पतिरयो निजः ऋसाम निर्वाणं भेषजं विशकं सन्न्यासकृचमशान्तो निष्ठा शान्तिपरायणः शुभाङ्गशान्तिरषष्ठा कुमुदकुवलेशयः मोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बरः श्रीधर श्रीसा श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गसितानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सङ्कीर्तिश्चिन्न संशयः उदीर्णः सर्वचक्षु अनीश शाश्वतस्थिरः भूषयो भूषणो भूति विशोकशोकनाशनः अर्चिष्मान् अर्चित कुम्भो विशुद्धात्मा विशोदनः अनिरुद्धो प्रतिरध्या प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः सूरः सौरिजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवकेशिहा हरिः कामदेवा कामबाला कामी कान्तकृतागमः अनिर्देश्यो गुरुविष्णो वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्म विब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाप्रमो महाकर्मा महातेजा महोरगः महाकृतुर्महायज्वो महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गते सत्कृते सत्ता सद्भूते सत्परायणः सूरसेनो यदुश्रेष्ठ सन्निवासा सुयामनः भूतावासो वासुदेवस्य वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो दापराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त सितमूर्तिसिताननः एको नैकस्सवक्यं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगस्यन्दनांगदी वीरः विषमशून्यो घृतासीरचलचलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत सुमेधामेधजो धन्या सत्यमेधादरादरः तेजो वृषोद्युतधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गताग्रजः चतुर्मूर्ते चतुर्बाहो चतुर्व्यूहा चतुर्गतिः चतुरात्मा चतुर्भावा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः सुभागो लोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवसुन्दरसुन्दो रत्ननाभासुलोचनः अर्को वाचसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महाकर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दा पर्जन्यः पावनो निलः अमृतासो अमृतपो सर्वज्ञः सर्वतोमुखः सुलभस्य वृतसिन्धा चतुर्तावणः न्यग्रोधो दुम्बरो स्वस्ता चाणो राम्रनिषूदनः सहस्राचे सप्तजिह्वा सप्तैका सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्प्रशस्तूलो गुणबृन्निर्गुणो महान् अधृतस्वधृतस्वास्या प्रार्वं सोपंसवर्धनः बालवृत्कथितो योगी योगी सर्वकामदः आश्रमश्रमणक्षामा सुपन्नो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैतादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्या सत्यधर्मपरायणः अभिप्राया प्रियार्होर्हा प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिद्विभुविभुः रविविरोचनः सूर्यः सवितारविलोचनः अनन्तोदभुग्धा सुखदोडैकदोग्रजः अनिर्विण्णसदामर्षि लोकाधिष्ठानमद्भुतः सनासनादनत्तमः कपिलः कपिरव्ययः स्वस्ति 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 दक्षिणः अरौद्रो कुण्डली चक्री विक्रम योजितशासनः शब्दातिगा सप्तसः शिशिरस्सर्वरीकरः अक्रोरप्यसरो दक्षो दक्षिणक्षणिम्वारः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुष्स्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपो अनन्तश्री जितमन्युर्भयावः चतुरश्लोकवीरात्मा विधिसोऽव्याधिसोऽधिसः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्मादि भीमो भीमपराक्रमः आधारनिलयोधाता पुष्पहासा प्रजाकरः उद्भव सर्वदाचारा प्राणपणः प्रमाणं प्राणनिलयं प्राणदुः प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा
ब्रह्मा जन्म मृत्युजरादिगः ऊर्ध्वस्वस्तरुस्तारा सविता प्रपितामह यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञप्रतिज्ञकृतयज्ञे यज्ञसाधनः यज्ञान्तकृतयज्ञगुह्यमन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैकानः समगायनः देवकीनन्दन षष्ठाक्षिति सपापनासनः शङ्खवृन्नन्दकी चक्री साङ्गदन्वागदाधरः रथङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधो नमः इति वनमाली गति साङ्गी सङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षत वनमाली गदीशकी चंकी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षत इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रे यजमानः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योदन समृद्धस्य शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मवर्धार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान्य सदोताय सुसद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यसा प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विद्यते भवन्त्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगातो मुच्यते रोगात् ततो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येत आपन्नावदः दुर्गाण्यतिकरत्यासु पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजयते इमं सर्वमधीयाना श्रद्धा भक्तिसमन्वितः युजेतात्मा सुखक्षान्ते श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न सुखामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीपुरुषोत्तमे यौश्चन्द्रार्क नक्षत्रं खं दिशो पूर्वहोततिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षोरगराक्षसं जगद्वसे वर्तते तं कृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहो क्षेत्रज्ञैव च सर्वधर्मानामाचारप्रथमं परिकल्पितः आचारप्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषेर्पितरो देवा महाभूतानि दातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा संख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महाभूतान्बुधव्योत्याननेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं सर्वं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्यैच्छे पुरुषश्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवं नमः इति अर्जुनोवाच पद्मपत्र विशालाक्ष पद्मनाभा सुरोत्तमा भक्तानामनुरक्तानां त्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयः ॐ नमः इति व्यासोवाच वासनात् वासुदेवस्य वासितं ते जगदत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पंडितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारिण ॐ नमः इति सञ्जयोवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो बोधिर्ध्रुवाणि तिर्मतिर्मम श्रीभगवानुवाच अनन्या सिद्धयुक्तो मां ये जनाः तेषां नित्यायुक्तानां योगक्षेमं महाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां
धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णा शिथिलाश्च भीता घोरेषु व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि इति श्रीमन्नारायणायेति समर्पयामि। देव्यो वाचा देवदेव महादेवा त्रिकालज्ञ महेश्वरा करुणाकर देवे सा भक्तानुग्रहकारका अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः ईश्वरो वाचा देवी साधु महाभागे महाभाग्यप्रदायितुं सर्वैश्वरकरं पुण्यं सर्वपापहरणासनं सर्वदारिद्र्यश्रवणं श्रवणात् मुक्तिमुक्तिदं राजवश्यकरं दिव्यं दुष्यात् दुष्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वराङ्गानां विधीनां नित्यदायितं समस्तदेव संसेव्यं हनुमान्यष्टसिद्धदं किमद्रवहनोक्तेन देवी प्रत्यक्षदायिकं तौ प्रीत्यद्य वर्षाणि समाहिताना शृणु अष्टोत्तरशतस्यास्या महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करन्यासः सा इत्यादि प्रकीर्तितः ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम् अभयप्रदां मणिगणैः नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरहर ब्रह्माद्भिसेवितां पार्श्वे पङ्कजशङ्खपद्मनिलयुक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते दौलरां सुखगन्धमार्गशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। हरिः ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रधां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचां पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं विद्यापुष्टां विभावरीं ऐदीं चैलीं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदरसम्भवाम् अनुग्रह पराबुद्धि कानगां हरिवल्लभाम् असोवाममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां कर्मां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिराम् इन्दुशीतलाम् आकालजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुधरां उदारङ्गां हरिणीं हेममालिनीं नरदान्यकरीं सिद्धिं श्रेणी सौम्यां शुभप्रदां रूपवेश्मकतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुपक्षसरसितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यदंसनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धर्व ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुकमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीदसादं नमतां शरण्ये। त्रिकालज्ञोजपेत् षण्मासं विजितेन्द्रियः दारिद्र्यं शरणं कृत्वा सर्वमाप्नोत्यर्थतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भृगुवारे सितं धीमान् पठेत् वत्सरमात्रकम् अष्टैश्वरमवाप्नोति कुबेरैव भूतले दारिद्र्यमोचनं नाम स्तोत्रम् अम्बाफलं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भृगुवारे भृक्वान्तु विद्वान् भोगान् अन्ते सायुज्यमाप्नुयात् प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये पठस्तु चिन्तयेत् देवीं सर्वाभरणभूषिताम् इति श्रीलक्ष्मी अष्टोत्तरनामस्तोत्रं सम्पूर्णम्। రేపటి నుంచి మనం సాయంత్రం 6:30కి కలుద్దాము. 6:30 నుంచి 7:30 జయలక్ష్మి.